श्रीवाराही द्वादशनामस्तोत्रम्। हयग्रीव उवाच। शृणु द्वादशनामानि तस्या देव्या गडोद्भवः। यदा कर्णनमात्रेण प्रसन्ना सा भविष्यति। पञ्चमे दण्डनादा च सङ्केता समयेश्वरी तथा समयसङ्केता वाराहि पुत्रिणी शिवा। वार्ताली च महासेना ब्याञ्जा चक्रेश्वरी तथा अरिग्निछेदि सम्प्रोक्तं नाम द्वादशकं मुने। नाम द्वादशकाभिक्य वज्रपञ्जरमत्यगः सङ्गडे दुःखमाप्नोति नगदासनमानवः। एतैर्नामपिरप्रस्था सङ्गेदां बहुदुष्टुवुः देशामनुग्रहार्थाय प्रसच्चाल च सा पुनः। इति श्रीब्रह्माण्डपुराणे ललितोपाख्याने सप्तदशोऽध्याये श्रीवाराही द्वादशनामस्तोत्रम्।